सर्वेभ्यो नमस्कारः। पुनः अस्माकं पाठः अस्ति वृत्तयः इति, तस्य अनुवर्तनं कुर्मः। तत्पूर्वं गतपाठे वृत्तिविषये किं किं चर्चितम् इति आदौ स्मृत्वा अग्रे गच्छामः। तर्हि वृत्तयः इति कश्चन पारिभाषिकशब्दः अस्ति। वृत्तिः बहुवचने वृत्तयः इति। अयम् अस्माकं व्याकरणग्रन्थे अष्टमः पाठः। वृत्तिः नाम किम्? परार्थाभिधानं वृत्तिः। परार्थं वक्तुं यस्य पदविशेषस्य प्रयोगः क्रियते तस्य पदविशेषस्य नाम अस्ति वृत्तिः। इत्युक्ते वृत्त्या यद्यपि किञ्चन पदं प्रयुज्यते किन्तु तेन पदेन सः एव पदार्थः न इष्यते, किन्तु अपरः पदार्थः इष्यते। अतः पर अर्थ अभिधानं। तद्यथा पाचकः। पाचकः इति पदस्य व्युत्पादनं पच् धातुः पुनश्च कृत् प्रत्ययः। पच् धातुः नाम पाकक्रिया, किन्तु पाचकः इत्यत्र केवलं पाकक्रिया इति अर्थः नास्ति, किन्तु यः पाकक्रियां करोति सः पाचकः इति। अतः स्वस्मिन् विद्यमानम् अर्थं संपूर्णं न त्यजति, संपूर्णमपि न स्वीकरोति। स्वस्मिन् पदे मूलपदे विद्यमानम् अर्थं किञ्चित् स्वीकृत्य अन्यपदार्थस्य विषये बोधयति। तादृशस्य पदविशेषस्य नाम एव वृत्तिः इति। साक्षात् अष्टाध्याय्यां वृत्तिशब्दः नास्ति। इत्युक्ते कुत्रापि अस्मिन् अर्थे वृत्तिशब्दः कस्मिंश्चित् अपि सूत्रे नास्ति। तर्हि अन्यैः वैयाकरणैः वृत्तिशब्दस्य प्रयोगः कृतः। पुनश्च भाष्ये पतञ्जलि महर्षेः भाष्ये अस्ति। तर्हि व्याकरणशास्त्रे कति वृत्तयः भवन्ति? पञ्चवृत्तयः। तत्र कृद्वृत्तिः। कृद्वृत्तिः नाम कृदन्तशब्दः इत्येव अर्थः। तर्हि तद्धितवृत्तिः, समासवृत्तिः, एकशेषवृत्तिः, सनाद्यन्तधातुवृत्तिः। अत्र अस्मिन् पाठे अष्टमे पाठे समासवृत्तिः न चर्चिता, यतोहि अस्मिन्नेव व्याकरणग्रन्थे समासस्य विषये बहुषु पाठेषु चर्चितः अस्ति। अतः अस्मिन् अष्टमे पाठे समासवृत्तिः न निरूपिता अस्ति। तर्हि आदौ अत्र कृद्वृत्तिः वर्तते। अत्र प्रथमं सूत्रमस्ति ण्वुल् तृचौ इति। तर्हि अनयोः द्वयोः अपि प्रत्ययोः योजनेन यत् पदं निष्पद्यते तत् पदं कर्तरि अर्थे भवति। कर्तरि अर्थे। कर्तरि अर्थे नाम कर्ता, कर्त्रर्थे। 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 अत्र कदाचित् लेखनसमये क्लेशः। कर्त्रर्थे भवति। इत्युक्ते कर्तारं बोधयति। हारकः, कारकः यः कार्यं करोति, हारकः यः हरणं करोति, कर्ता यः कार्यं करोति, हर्ता यः हरणं करोति। पुनश्च अत्र अचः यत् इति अस्ति। स्मर्तव्यं यत् केभ्यः पदेभ्यः अथवा केभ्यः शब्देभ्यः कृत् प्रत्ययः योज्यते? केवलेभ्यः धातुभ्यः एव कृत् प्रत्ययाः योज्यन्ते। तर्हि आदौ धातुपदं भवेत्, तदनन्तरं कृत् प्रत्ययः। तर्हि निष्पद्यमानं पदं भवति कृदन्तं पदम्। तर्हि यदा धातुः अचः अस्ति इत्युक्ते अच् अन्तः अजन्तः, अच् अन्तः अजन्तः, अजन्तात् धातोः यत् प्रत्ययः विधीयते। तर्हि अच् वर्णः अन्तिमः वर्णः भवतु धातौ। अत्र ची इति इकारः, जी इति इकारः। यत् इति प्रत्ययं योजयामः चेत् चेयं जेयम् इति रूपस्य निष्पत्तिः। अर्थः अस्ति योग्यतार्थे।
चेतुं योग्यं जेतुं योग्यम् अस्मिन् सन्दर्भे अस्माभिः भजगोविन्दस्य कश्चन श्लोकः अपि दृष्टः। तदनन्तरम् अत्र तृतीयं सूत्रं वर्तते तव्यत् तव्य अनीयरः। अत्र द्वन्द्वसमासः तव्यत् च तव्य च अनीयर्च तव्य च अनीयर्च। तर्हि त्रयाणामपि प्रत्ययानाम् अर्थः तु समानः। आङ्ग्लभाषया वक्तव्यं चेत् शुड् मस्ट् इति अर्थे। तव्यत् तव्य इत्यनयोः प्रत्ययोः रूपसाम्यं वर्तते। एधितव्यं चेतव्यः अत्र नपुंसकलिङ्गम् अत्र पुल्लिङ्गं तावानेव भेदः। किन्तु तव्य तव्य इति पदभागः योज्यते। अनीयर् इति अनीय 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 इति रूपभागः अवशिष्यते प्रत्ययात्। अर्थः तु समानः किन्तु रूपभेदः क्वचित् अस्ति अनयोः मध्ये। तव्यत् तव्य यद्यपि रूप सामान्यम् अस्ति तथापि तत्र कश्चन स्वरभेदः लक्षितः। किन्तु स्वरभेदात् किं तात्पर्यम् इत्यस्मिन् विषये सम्प्रति मम ज्ञानं नास्ति। भावार्थे कर्मार्थे च भवति। ये धातवः अकर्मकाः तत्र भावार्थे, ये धातवः सकर्मकाः तदा निष्पद्यमानं पदं कर्मार्थे भवति। अत्र चतुर्थं सूत्रम् अस्माभिः अवलोकितं निष्ठा। निष्ठा इत्यपि काचित् संज्ञा अस्ति अष्टाध्याय्यां साक्षात् सूत्रेषु प्रयुक्तम् अत्रैव अस्ति। तृतीयाध्याये प्रथमे पादे द्व्यधिकैकशततमं सूत्रं। तर्हि अत्र निष्ठा नाम क्त क्तवतु प्रत्ययद्वयस्य समाहारेण निष्ठा इति संज्ञापदं निर्मितं। तर्हि क्त इति भूतकालार्थे, तवतु इत्यपि भूतकालार्थे। किन्तु क्त इति यदि अकर्मकः धातुः चेत् भावार्थे, यदि सकर्मकः धातुः चेत् कर्मार्थे। तवतु इति कर्तृर्थे। अत्र अस्माकं विशेषम् अवधानं भवतु। तदनन्तरं द्वितीया वृत्तिः तद्धितवृत्तिः। तद् इयं वृत्तिः अस्माभिः आरब्धा। तस्य अपत्यम् अस्मिन् सन्दर्भे स्मर्तव्यं यत् अपत्यं नाम साक्षात् किं जनितस्य नाम भवति अथवा तस्मिन् गोत्रे उत्पन्नं तदपि अपत्यम् इति उच्यते। तत्र अतः अत्र स्मर्तव्यं तद्धितप्रत्ययाः केभ्यः पदेभ्यः योज्यन्ते न तु धातुभ्यः किन्तु प्रातिपदिकेभ्यः। प्रातिपदिकम् आदौ प्रातिपदिकं भवतु तस्मात् तद्धितप्रत्ययः योज्यते। तद्धितः प्रत्ययः तदा तद्धितवृत्तिः इति निष्पद्यते। अतः अत्र यदा प्रातिपदिकस्य अन्तिमः वर्णः अकारः अस्ति, ह्रस्वः अकारः, तदा इ इति प्रत्ययस्य योजनं कर्तव्यं। दक्षस्य दाक्षिः, दशरथस्य दाशरथिः। अस्य इः, अह नाम विष्णुः। तत्र इः इति प्रत्ययस्य योजनेन यद्रूपं प्राप्यते तद् इः इति। इः नाम प्रद्युम्नः। स्त्रीभ्यः ढक्। अत्र अपत्यस्य निर्देशः पितृपदेन कृतः, दाक्षिः दाशरथिः। यदि मातृपदेन अपत्यस्य निर्देशः कर्तव्यः चेत् तर्हि तत्र स्त्रीभ्यः ढक् इति अपरं सूत्रं वर्तते। अत्र एतानि सर्वाणि अपि स्त्रीलिङ्गपदानि। सुपर्णा, विनता, गंगा, राधा, कुन्ती इति। क्वचित् आकारान्तः क्वचित् ईकारान्तः। एतेभ्यः स्त्री प्रत्ययान्तेभ्यः शब्देभ्यः अपत्यार्थे ढक् प्रत्ययः योजनीयः। तदा प्राप्यमानं शब्दरूपं भवति सौपर्णेयः, वैनतेयः, गाङ्गेयः, राधेयः, कौन्तेयः इति। अत्र केचन नियमाः सन्ति। आदिवृद्धिः कौ अभवत्, रा एव,
वि वै अभवत् सु इत्युक्ते तत्र आदिवृद्धिः इति जायते इति अन्ये केचन नियमाः अपि तत्र सन्ति अधुना अस्माकं कृते प्रक्रियायाः ज्ञानं न अपेक्षितं किन्तु सूत्रं सूत्रवृत्तिः उदाहरणानि इति भागत्रयम् अस्माभिः अध्येतव्यम् तदनन्तरम् एतद् अन्तिमं सूत्रं गतपाठे अवलोकितं तेन रक्तं रागात् पूर्वं षष्ट्यर्थे आसीत् अत्र तृतीयान्तात् प्रातिपदिकात् तर्हि प्रातिपदिकं प्लस् तद्धितप्रत्ययः इस् इक्वल् टु तद्धितवृत्तिः इति उक्तम् अत्र तृतीयान्तात् प्रातिपदिकात् पुनश्च अत्र कीदृशः प्रातिपदिकशब्दः भवेत् इत्युक्ते रञ्जकद्रव्य भवेत् रञ्जकद्रव्यं भवेत् रञ्जकद्रव्यं नाम यस्मात् द्रव्यात् वर्णस्य उद्भवः भवति तादृशात् प्रातिपदिकात् एव एषः प्रत्ययः अत्र पत्रेण दृश्यते अण् इति प्रत्ययः प्रायः भवतां ग्रन्थेषु दृश्यते स्पष्टम् अत्र किञ्चित् न दृश्यते अण् इति प्रत्ययः तर्हि कषायेण रक्तं काषायं काषायं किं काषायं वस्त्रमिति विशेष्य विशेषणभावः कौसुम्भं वस्त्रम् इति कुसुम्भ इति पुष्पविशेषः स्यात् कुसुम्भेन रक्तं कौसुम्भम् एतत् पर्यन्तम् अस्माभिः गतपाठे पठितम् अत्र संशयः अस्ति चेत् प्रश्नः प्रष्टव्यश्चेत् विरामं स्वीकृत्य तस्य चर्चां कुर्मः किमपि नास्ति चेत् अग्रे गच्छामः किमपि नास्ति महोदय तर्हि अग्रे गच्छामः तर्हि अत्र अस्ति तद् अस्य अस्ति अस्मिन् इति मतुप् पुनरेकवारम् अत्र स्पष्टं लिखामि सन्धियुक्तं पदम् अस्ति तर्हि विभजनं करोमि तत् प्लस् तत् अस्य तद् अस्य अस्ति तद् अस्य अस्ति अस्मिन् इति मतुप् तर्हि अत्र विकल्पद्वयम् एकमस्ति तत् अस्य अस्ति अथवा तत् अस्मिन् अस्ति इति विकल्पद्वयं भवति तदेव एतत् सूत्रम् अस्मान् बोधयति तद् अस्य अस्ति अथवा तत् अस्मिन् अस्ति तस्मिन् सन्दर्भे तादृशम् अर्थं प्राप्तुं मतुप् प्रत्ययस्य प्रयोगः क्रियते मतुप् प्रत्ययः अपि तद्धितप्रत्ययः तर्हि प्रातिपदिकम् एव भवेत् आदौ तदनन्तरं मतुप् प्रत्ययः तदनन्तरं मतुबन्तं पदं प्राप्यते तर्हि अत्र वृत्तिं पठामः प्रथमान्तः अत्र किम् अस्ति तदा प्रादितः इति वा तदादितः अस्तु तदादितः प्रथमान्तः तदादितः तदर्थस्य अस्ति अर्थसामानाधिकरण्ये अस्य अस्मिन् इति वा अर्थे मतुप् स्यात् यदि वयम् उदाहरणानि पश्यामः सम्यक् भवति महोदय एकवारं स्प्लिट् करोतु तत् अर्थस्य अस्ति क्षम्यताम् अर्थ सामानाधिकरण्ये
सामानाधिकरण्ये सामानाधिकरण्ये तदनन्तरम् अस्य अस्मिन् इति वा स्पष्टं वा तत् अर्थस्य अस्ति अर्थसामानाधिकरण्ये अस्मिन् वा अर्थे मतुप् स्यात् इत्यस्य कः अर्थः? इदानीम् अत्र श्रीमान् इति पदं स्वीकुर्मः। श्रीमान् इति भवति। तर्हि श्रीः प्लस् मतुप् प्रत्ययः, मतुप् प्रत्ययस्य योजनेन अवशिष्टं रूपं भवति मत् मत् अथवा क्षम्यतां मत् दीर्घः नास्ति, मत् अथवा वत्, मत् अथवा मत्। पुल्लिङ्गे मान् अथवा वान्, स्त्रीलिङ्गे मतिवति मतिवति इति, नपुंसकलिङ्गे मत्वत् इत्येव। एतत् नपुंसकलिङ्गं, पुल्लिङ्गं, स्त्रीलिङ्गं, NPS। श्रीः अस्य अथवा श्रीः अस्मिन् अस्ति इति अर्थे श्रीमान्। तर्हि सामानाधिकरण्यम् इति किम्? सामानाधिकरण्यम् अधिकरणं, समानम् अधिकरणं, समानम् अधिकरणं। तर्हि इदानीं स्वीकुर्मः कश्चन मनुष्यः अस्ति। तर्हि अस्मिन् मनुष्ये श्रीः अपि अस्ति, मनुष्यत्वम् अपि अस्ति। समानम् अधिकरणम्। एवं गोमान्, अत्र अस्मिन् इत्यस्य अपेक्षया अस्य युक्ततरं भवति। यतोहि गावः न कस्मिन्नपि जने अन्तर्भवति, किन्तु तस्य समीपे, तस्य निकटं, तस्य पार्श्वे, तस्य अधीने भवन्ति। अतः गोमान्, गावः अस्य सन्ति इति गोमान्। श्रीः अस्मिन् अस्ति इति श्रीः अस्मिन् अस्ति इति श्रीमान्। रूपम् अस्मिन् अस्ति इति रूपवान्। रूपं नाम सुरूपं, सुष्ठुरूपम् अथवा अस्यापि शक्यते। अत्र स्पष्टता अस्ति वा? ಯಾರಲ್ಲಿ ಆ ಗುಣ ಇದೆಯೋ ಅವರು ರೂಪವಾನ್ ಶ್ರೀಮಾನ್ ಅಂತ ಆಗುತ್ತೆ ಅಂತನಾ ಹೇಳ್ತಿರೋದು? ಹೌದು. तर्हि इदानीं हनुमान् इति पदं पश्यामः। हनुमान्, हनुमान् इत्यस्य कः अर्थः? अत्र हनुशब्दः पुनः मतुप् प्रत्ययः इस् इक्वल् टु हनुमान्। हनु इत्युक्ते जॉ। तर्हि ನಮ್ಗೆ ಯಾರಿಗೂ ಇಲ್ವಾ? ನಮಗೂ ಇದೆ ಅಲ್ವಾ? ಅವಾಗ ನಾವು ಹನುಮಂತರಾಗ್ಬೋದಾ ಅಂದ್ರೆ ಅಲ್ಲ. ವಿಶೇಷವಾಗಿ ಇಟ್ ಇಸ್ ಮೋರ್ ಪ್ರೊನೌನ್ಸ್ಡ್, ಇಟ್ ಇಸ್ ಲಾರ್ಜರ್, ದಟ್ ಇಸ್ ಅನ್ ಯುನೀಕ್ ಫೀಚರ್. ವಿಶೇಷವಾಗಿ ಆಂಜನೇಯಸ್ಯ ಹನುಭಾಗಃ ದೃಶ್ಯತೆ, ಅತಃ ಸಹ ಏವ ಹನುಮಾನ್ ನ ವಯಂ. कश्चन धनवान् श्रीमान् इति चेत् सर्वेपि धनवन्तः एव। कस्यचित् निकटम् अधिकं धनं, कस्यचित् निकटं स्वल्पं धनं, किन्तु धनवान् इति शब्दस्य प्रयोगः दरिद्राणां कृते न युज्यते, धनिकानां कृते एव युज्यते। अस्य अस्ति, अस्मिन् अस्ति इत्युक्ते प्राचुर्येण अस्ति, आधिक्येन अस्ति, भूरिशः अस्ति इति अर्थः अत्र ग्राह्यः। महोदय, अस्य अस्मिन्
गोमान् इति शब्दे कथम् अस्य आगच्छति, अस्मिन् किमर्थं न आगच्छति? अस्मिन् नाम इदानीं गोमान् इति कश्चन प्रायः गोपालः वा भवतु अथवा कश्चन अध्यक्षः यस्य गोष्ठानि वर्तन्ते, गोष्ठानि अथवा गोशालाः वर्तन्ते। इदानीं तस्मिन् अध्यक्षे गावः सन्ति वा? तस्मिन् अध्यक्षे नाम तस्मिन् जने इदानीं मयि गुणाः भवन्ति, मयि अङ्गानि भवन्ति, मयि इन् मी मयि गावः न भवन्ति। ओके ओके ओके। मम गावः भवन्ति। अस्य नाम षष्ठी विभक्तिः, अस्मिन् नाम सप्तमी विभक्तिः। षष्ठी विभक्तिः नाम सम्बन्धार्थः, सप्तमी विभक्तिः नाम अधिकरणम्। अधिकरणं नाम तत्र तस्मिन् इति साक्षात् मयि। Okay, how can it be रूपवान्? asya will come for रूपवान्. रूपवान् इत्यत्र अस्मिन् अपि भवति, अस्मिन् एव प्राय अस्मिन् अस्य उभयता युज्यते, यतोहि तथा इदानीं तस्य मुखं सुन्दरम् अस्ति इति वयं वदामः किल। तस्य मुखं सुन्दरम् अस्ति अथवा तस्मिन् मुखं सुन्दरम् अस्ति। कथं वयं वाक्यं वदामः? तस्य मुखं सुन्दरम् अस्ति एव। इत्युक्ते सः भिन्नः, तस्य मुखं भिन्नम्। मुखमिति तस्य कश्चन भागः, अतः अत्र रूपम् अस्य। इदानीं रूपम् इति कदाचित् मुखं दृष्ट्वा एव जनाः वदन्ति रूपवान् वा रूपवती वा इति। कदाचित् सम्पूर्णं शरीरमपि दृष्ट्वा मिस् यूनिवर्स् मिस् वर्ल्ड् मध्ये, किन्तु सामान्य व्यवहारे रूपं दृष्ट्वा रूपवती रूपवान् एषः इति व्यवहारः भवति। अतः अस्य इत्यस्य प्रयोगः। महोदय, आङ्ग्लभाषापि भाषायापि इदं प्रयोगम् अस्ति महोदय। उदाहरणार्थं ही मैन, सूपर मैन, स्पाइडर मैन। But we will not say beautiful man. तत्र एकपदत्वेन प्रयोगः नास्ति। इदानीं he is a beautiful man, he is a smart, he is a handsome man. तत्र विशेषण he man, superman. he man, superman इति इदानीं handsome इति वक्तव्यं चेत् he is smart इति वदामः अथवा he is handsome इति वदामः। समीपमेव महोदय, किञ्चित् सम्बन्धम् अस्ति। सम्बन्धः तु अस्ति एव, आमाम् अवश्यं। कदाचित् भवान् हास्यार्थं वदति, अहं गभीरतया विश्लेषणं करोमि। अस्तु, किञ्चित् किञ्चित् हास्यमपि करणीयं महोदय। आमां सत्यं सत्यम्। as entertaining ಭವತಿ ಇತಿ। ಚೈತ್ರ ಅವರೆಲ್ಲ ಸರ್ ತುಂಬಾ ಗಂಭೀರ ಆಗ್ಬಿಡ್ತಾರೆ, ರೂಪ ಚೈತ್ರ ಇವರೆಲ್ಲ ತುಂಬಾ ವೆರಿ ಸೀರಿಯಸ್ ಪೀಪಲ್. ಮಹೋದಯ, ಈ ಕಾಲ ಎಳೆಯೋದು ಸಾಲದ ನಿಮ್ಗೆ, ಇನ್ನ ಎಳಿಬೇಕಾ? ಇಲ್ಲ, ನನಗೆ ಸಮಾಧಾನನೇ ಇಲ್ಲ. ಕುತ್ರ ವತ್ ಕುತ್ರ ಮತ್ ಇತಿ ಜ್ಞಾನಂ ಸ್ಪಷ್ಟಂ ವಾ? ಚೈತ್ರ, ಆನ್ಸರ್ ದಿ ಕ್ವೆಶ್ಚನ್. ಶ್ರೀಮಾನ್ ಗೋಮಾನ್ रूपवान्। तर्हि इदानीम् अहं वदामि, लता, क्षम्यतां, लता प्लस मतुप् किं रूपं? स्त्रीलिङ्गे। लतावती। लतावती, लतावती अथवा लतामती। लतामती, लतावती एव इति मन्ये। तदेव युज्यते। तर्हि अकारः आकारः अस्ति चेत् वत्, अन्यत्र सर्वत्र मत्। कीर्तिवती, इकारः कीर्तिवती, इकारः उकारः ओकारः तत्र सर्वत्र स्पष्टम् अस्ति। आकार तत्रैव
क्वचित् संशयः। अनन्तरम् एकवारं पुनः अष्टाध्यायीं पश्यामः। तत्पूर्वम् अत्र पाठं समापयित्वा तत्र गच्छामः। इदानीम् अग्रिमं सूत्रं तद्धितप्रत्ययः एव। तस्य भावः इत्यस्मिन् अर्थे अत्र प्रत्ययद्वयमस्ति। त्वप्रत्ययः इति एकः प्रत्ययः त्व इति, अपरः प्रत्ययः तल्। तर्हि त्वतल् द्विवचनं रूपं त्वतलौ, त्वतल् त्वतलौ त्वतलः। तर्हि हलन्तशब्दवत् भवत् भवन्तौ भवतः तद्वत् त्व त्वतल् त्वतलौ त्वतलः। तर्हि त्व इति एकः प्रत्ययः, तल् इति एकः प्रत्ययः। त्व इति योजयामः चेत् नित्यनपुंसकलिङ्गं रूपं। मनुष्यः मनुष्यत्वं, गोत्वं, पुरुषत्वं, स्त्रीत्वं, जनकत्वं, भक्तित्वं, तत्र सर्वत्र नपुंसकलिङ्गं रूपम् एव। तल् इति प्रत्ययस्य योजनेन नित्यस्त्रीलिङ्गरूपं। मनुष्यता, गोता, स्त्रीता, भक्तिता इति। तर्हि पशुता, गोत्वम् इति उदाहरणद्वयं दत्तं। षष्ट्यन्त्यात् भावः इत्यर्थे तु त्व प्रत्ययः तल् प्रत्ययः स्यात्। त्व प्रत्ययः तल् प्रत्ययः स्यात्। प्रत्ययद्वयमपि सर्वेभ्यः शब्देभ्यः योजयितुं शक्यते। पुल्लिङ्ग नास्ति वा? पुल्लिङ्गे नास्ति वा? नास्ति नास्ति, नपुंसकलिङ्गम् अथवा स्त्रीलिङ्गम्। तर्हि अग्रे गच्छामः। अतीव सरळ ಮಹೋದಯ, ಅಂದ್ರೆ ಪುರುಷರೆಲ್ಲ ಭಾವನೆ ಇಲ್ಲದೆ ಇರೋರು ಅಂತಂದ. अत्र लिङ्गं सर्वदा हास्यार्थम् उक्तवान्, तथापि अहं तत्त्वं प्रतिपादयामि। लिङ्गं व्याकरणशास्त्रे संस्कृतभाषायां लिङ्गं पदस्य न तु पदार्थस्य, अतः अत्र भेददृष्टिः न कर्तव्या। तत्र स्त्रीलिङ्गम् अस्ति, नपुंसकलिङ्गम् अस्ति, तर्हि किं पुमांसः त्यक्ताः वा इति तत्र संशयः न कर्तव्यः, यतोहि लिङ्गं पदस्य न तु पदार्थस्य। अस्तु, भावः इत्यस्य अर्थः ज्ञायते वा? अत्र भावः इति पदस्य कः अर्थः? फीलिङ्ग् इति नास्ति। भावः इति पदस्य कः अर्थः? ಭಾವः फीलिङ्ग् नास्ति। फीलिङ्ग् इति अर्थः अत्र नास्ति। इदानीम् अहं किमपि एवं रचयामि, अस्य नाम किं भवति? घटः। तत् कथं भवति उक्तवती अयं पदार्थः घटः इति? पात्रं दृष्ट्वा। किं दृष्ट्वा? चित्रं दृष्ट्वा। चित्रे किं दृष्ट्वा? घटं दृष्ट्वा। घटः नास्ति किल अत्र साक्षात्। चित्रे भवती किं दृष्ट्वा घटः इति उक्तवती? डिस्क्रिप्शन् दृष्ट्वा कथं भवति इति। तर्हि आकृतिं दृष्ट्वा, आकृतिः इत्युक्ते फार्म्, आकृतिं दृष्ट्वा। इदानीम् अहम् एवं रचयामि। अयं घटः वा? न, भिन्नघटं। भिन्नः घटः इत्युक्ते भग्नजातः घटः। भिन्नः नाम भग्नजातः इति अर्थः। भिन्नः घटः, किन्तु घटः वा? घटः एव। इदानीम् अहम् एवं रचयामि।
एतत् किं घटः वा? न किम् एतत्? कूपी। किमर्थं कूपी इति उक्तवती? लम्बः अस्ति, भिन्नमस्ति। आकारं भिन्नम् अस्ति। आकारः भिन्नः अस्ति। तर्हि यद्यपि अत्र पदार्थद्वयं भिन्नः अस्ति, भिन्नः नाम भेदः, पदार्थद्वयोः मध्ये भेदः अस्ति, अयमपि घटः अयमपि घटः, तर्हि आकृतिभेदः अस्ति, अत्र पूर्णतया अस्ति, अत्र भग्नः कश्चन भागः अस्ति, तर्हि आकृतिभेदः अस्ति ए एंड बी मध्ये, तथापि उभयोः अपि नाम घटः इति वर्तते। तर्हि सामान्यं किम् अस्ति अत्र? There is something common in both, there is something different in both. The common element is called bhava. That kanthabhagah bhavatu, mukhabhagah va bhavatu. So the common element, which is the essential features of a pot ಘಟ ಅಂದ ತಕ್ಷಣ ಅದು ಉದ್ದಕ್ಕಿರಂಗಿಲ್ಲ, ಅದು ಈ ತರ ಫ್ಲಾಟ್ ಇರಂಗಿಲ್ಲ, ಅದು ಈ ತರ ಗುಂಡಾಗೆ ಇರಬೇಕು, ಮೂತಿ ಸ್ವಲ್ಪ ಚಿಕ್ಕದಿರ್ಬೇಕು, ಈ ತರ ಒಂದು ಆಕಾರ ನೋಡಿದ ತಕ್ಷಣ ಘಟ ಅಂತ ನಾವು ಹೇಳ್ತೀವಿ. ಸೊ ವಾಟ್ ಇಸ್ ದ ಕಾಮನ್ ಎಲಿಮೆಂಟ್ ಬಿಟ್ವೀನ್ ದೀಸ್ ಟು ಅಂದ್ರೆ ಭಾವ. ಸರಿ, ಆ ಭಾವವನ್ನು ಹೇಳಿಕ್ಕೆ ಆ ಪ್ರತ್ಯಯನ್ನು ಯೂಸ್ ಮಾಡಬೇಕು. ಸೊ ವಾಟ್ ಇಸ್ ಕಾಮನ್ ಇನ್ ದೀಸ್ ಟು ಎ ಅಂಡ್ ಬಿ ಅಂದ್ರೆ ಘಟತ್ವಂ ಇಸ್ ಕಾಮನ್. ಇವಾಗ ಲೆಟ್ಸ್ ಟೇಕ್ ಅ ಸಿಂಪಲ್ ಎಕ್ಸಾಂಪಲ್. ಮಾರುತಿ, ಮನೋಜ್, ಚೈತ್ರ, ಇನ್ಯಾರಿದ್ದಾರೆ ಕ್ಲಾಸ್ ಅಲ್ಲಿ? ಸವಿತಾ. 4 ಜನರಲ್ಲಿ are we all same? Each one of us has different features. Gender ಎರಡು ಸೇಮ್, in 2 members different, but each one of us are in a different age, different hair color, different facial features, yet what makes us all same? bhavah. atra kah bhavah? manushyattvam. That which is common in all of us, though individually different, A, B, C, D, individually we are different, but the common elements in all of us is manushyatvam. Now define manushyatvam. मनुष्यस्य भावः तत्तु विग्रहवाक्यं. मनुष्यस्य भावः मनुष्यत्वं. कः मनुष्यस्य भावः कः? मनुष्यः यः सः हसति, वदति, आलोचनं करोति, स एव मनुष्यः. इदानीं हसति, वदति, आलोचनं करोति इति गुणत्रयम् उक्तवान् अथवा कर्मत्रयम् उक्तवान्. इदानीम् अहम् एकम् अधिकं योजयामि. अन्यान् मारयति. मारयति नाम मरणं कारयति. मारयति. यदि कश्चन अन्यान् मारयति तस्मिन् मनुष्यत्वम् अस्ति वा? अस्ति. न. तर्हि किम् अस्ति तस्मिन्? सः कीदृशः भवति? क्रूरत्वं भवति. क्रूरत्वं. तस्य नामेव राक्षसः. राक्षसत्वम्. इदानीम् आकारेण समानः सः अपि. तस्यापि हस्तद्वयं, पादद्वयम्, एका नासिका, नेत्रद्वयं सर्वम् अस्ति, किन्तु मनुष्यत्वं नास्ति तस्मिन्. एवमेव केचन साधवः, तेषु मनुष्यत्वादपि अधिकं दैवत्वं वर्तते. दैवत्वं वर्तते. करुणाभावस्य आधिक्यम्, अनुग्रहस्य शक्तिः इत्यादिकम्. अतः भावः नाम अत्र समानः धर्मः. समानः धर्मः. भिन्नेषु पदार्थेषु, सजातीयेषु पदार्थेषु समाना जातिः अत्र, तथापि कश्चन समानः धर्मः अस्ति, कश्चन व्यत्यासः अपि दृश्यते. किन्तु यः समानः धर्मः अस्ति तस्य संज्ञापदम् एव भावः इति. तदेव अत्र अनेन प्रत्ययेन उच्यते. घटत्वं घटता इति. अस्तु, तर्हि अग्रे गच्छामः. तर्हि भावार्थे अपरः अपि प्रत्ययः अस्ति. वर्णदृढादिभ्यः श्यञ् इति. तर्हि यदि वर्णवाचकानि पदानि सन्ति
पुनश्च दृढादिभ्यः दृढः इति कश्चन गणः गणपाठे गणः अस्ति यत्र प्रथमं पदं दृढः इति तेभ्यः पदेभ्यः त्वत् त्व पुनश्च तल् न योजनीयं केवलं श्यै योजनीयं वर्णवाचक षष्ट्यन्त्या दृढादिभ्यश्च षष्ट्यन्ते भावार्थे प्रत्ययः भवति तर्हि इक चकारात् इमनिच्चपि तर्हि अपरः अपि प्रत्ययः उक्तः तद् भवति अस्माकं कृते तु अत्र श्यै इत्येव तर्हि श्यै इत्यस्य शौक्यं दृढिमा दृढस्य भावः दार्ढ्यम् अत्र विकल्पेन क्षम्यताम् अपवादः नास्ति विकल्पेन दृढत्वम् अपि शक्यते दृढता अपि शक्यते किन्तु तदतिरिच्य दार्ढ्यम् अपि शक्यते. The previous two pratyayas can be added to the full universe of words, but for these varna and drudhadibhyaha, in addition to these two, you can add shai also. The third pratyaya available for a specific subcategory. Dardhyam, shaukyam, shuklatvam, shuklata, shaukyam. Drudhatvam, drudhata, dardhyam. एतत् स्मर्तव्यं श्यै इति अपरः कश्चन प्रत्ययः न सर्वेभ्यः पदेभ्यः किन्तु केभ्यश्चित् पदेभ्यः एव तत्र कस्माश्चित् शब्दः आयाति कृपया म्यूट् कुर्वन्तु शब्दः आयाति अस्तु अत्रापि आदिवृद्धिः भवति शुकारस्य शौ दृ ऋ इत्यस्य दार् आर् वृद्धिः भवति पुनश्च यकारः शौक्ल्यं दाढ्यम् इति पुनश्च नित्यं नपुंसकलिङ्गम् एतत् श्यै प्रत्ययः महोदय एतत् सर्वं दृढगणे अस्ति वा वर्णस्य उदाहरणम् अस्ति शुक्लस्य भावः वर्णपदं दृढगणे दृढस्य उदाहरणं दत्तमस्ति तर्हि दृढगणे अन्ये के शब्दाः सन्ति इति एकवारं पश्यामः दृढ So this sutra is for two things. One is for Varna and another one is for Drudagana. Drudadibhyah. Oh, sorry. Varna Drudadibhyah itself is a Gana's name. I'm sorry. Varna Drudadibhyah is the Gana's name. We'll just see. So Druda, Vruda, Parivruda. Oh, okay. Sorry. Varna is color and Drudadihi. So the first word is Druda only. Varna is for all colors and this. So Druda, Vruda, Parivruda, Brusha, Krisha, Vakra, Amra, Krishtra, Lavanyam iti bhavati. Shita, Shaityam, Ushna, Aushnam, Pandita, Pandityam, Madhura, Madhuryam, Murkhatvam. Murkhatvam iti Praktanam Sutram. Atra Shyai. Maurkyam. Maukyam. Muka. Maukyam. Sthira. Sthairyam. Krishta. Krishtyam. Karshtyam. ऋकारस्य आर् इति भवति कृष कार्श्यम् एवम् एकवारम् एतत् सूत्रं पश्यामः वर्ण नाम सर्वे वर्णाः वा तत्र भेदः अस्ति वर्णवाचिभ्यः वर्णः नाम कलर् शुक्ल हरित पीत कृष्ण कार्ष्ण्यं पीत पैत्यं भवति वा हरितं हारित्यं शुक्लं शौक्ल्यं कृष्णस्य भावः कार्ष्ण्यं पीतस्य भावः पैत्यं हरितस्य भावः हारित्यं दृढस्य भावः दार्ढ्यं परिवृढस्य भावः पारिवृढ्यं भृशस्य भावः बार्ष्यं कृशस्य भावः कार्ष्यं चक्रस्य भावः चाक्र्यं लवणस्य लावण्यं अम्लस्य आम्ल्यं
शीतं शैत्यम्, उष्णः औष्ण्यं, जडः जाड्यं, पंडितपाण्डित्यं, मधुरमाधुर्यं, बालबाल्यं, तरुणतारुण्यं, स्थिरस्थैर्यम्, आकृष्ट आकृष्ट्यं, दीर्घदैर्घ्यं तथा इदानीं श्यञ् इति तत् अत्र अस्मिन्नेव सूत्रे अपरः अपि प्रत्ययः अस्ति इमनिच्। इमनिच् यत्र तत्र आदिवृद्धिः भवति स्म, अत्र आदिगुणः भवति। दृ तत्र पाठे एकवारं दर्शयामि। दृढस्य भावः द्रढिमा, शुक्लस्य भावः शुक्लिमा। इमनिच् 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 तर्हि इमा इमा इति रूपम् अवशिष्यते, नित्यस्त्रीलिङ्गम्, अत्र नित्यनपुंसकलिङ्गम्। तस्य शास्त्रेषु द्रढिमा श्लाघनीया। मारुतिमहोदयस्य काव्यरचनायां द्रढिमा प्रशंसनीया। I like it, I like it, I like it. द्रढिमा इति। तर्हि अत्र इमनिच् इमनिच् अस्मिन् वर्तमानसमर्थः विशेषण किमपि उक्तं चेत् पश्यामः। अस्तु, तावदेव। अनेन तद्धितवृत्तिः समाप्ता। अस्माभिः दृष्टं गतपाठे कति तद्धितप्रत्ययाः सन्ति इति। प्रायः 300 तद्धितप्रत्ययाः स्युः, किन्तु अत्र अस्माकं पाठ्यक्रमे 5 वा 6 वा प्रत्ययाः एव सन्ति। अधुना सनाद्यन्तधातुवृत्तिः। सनाद्यन्तधातुवृत्तिः धातोः कर्मणः समानकर्तृकात् इच्छायां वा इषि कर्मणः इषिणा एककर्तृकात् धातोः सन् प्रत्ययः वा स्यात् इच्छायाम्। कार्यं कर्तुम् इच्छा, तत्र सन् प्रत्ययः भवति इति धातोः कर्मणः इति सूत्रं स्पष्टं ज्ञातुम् अत्र एकवारम् अष्टाध्यायं पश्यामः। नीलेश महोदय अपि अत्र विवरणं न दत्तवान्। तदेव सन् प्रत्ययः। इदानीं सनादिप्रत्ययाः इत्यपि एकः गणः अस्ति। सनादिप्रत्ययाः इति एकः गणः अस्ति। तर्हि अत्र किम् अस्ति? धातोः कर्मणः समानकर्तृकात् इच्छायां वा इति। तर्हि अस्य अर्थः कः? इषि कर्म, इच्छाकर्म यः धातुः इषिणा एव समानकर्तृकः, तस्माद् इच्छायाम् अर्थे वा सन् प्रत्ययः भवति। कर्मत्वं समानकर्तृकत्वं च धातोः अर्थद्वारकं। कर्तुम् इच्छति, चिकीर्षति, धातुग्रहणं किम् अस्य तद्भवतु। सनादिप्रत्ययाः एकः गणः अस्ति। तदहं पूर्वं तस्य गणस्य रचनां कृतवान्, तदेकवारं दर्शयामि। व्याकरणं कस्मिन् सनादिप्रत्ययः अत्र समासः 3 एते सर्वे सनादिप्रत्ययाः। यत्र सन् इति आदिमः प्रत्ययः। केचन सनादिप्रत्ययाः धातुभ्यः योज्यन्ते। सन्, निच्, यङ्, यक्, आय, इयङ्, निङ्। एते 1 2 3 4 5 6 7 pratyayas are added only to dhatus. Then kyach, kamyach, kyai, kyang, kyang, kyash, kyach, kamyach, kyang, kyash, these are added to subhantas.
Then there is another nich and quip which is added to Pratipadikas. So unlike Tadhita is only added to Pratipadika, Subanta, then Krit is added to Dhatu, but Sanadi Pratyaya, group of 12 Pratyayas, again nich is double counted here because some nich can be added to Dhatu, some nich can be added to Pratipadika. So overall 12 Pratyayas only. Some can be added to Dhatu, some can be added to Subanta, and some can be added to Pratipadika. That common knowledge we should just have. Okay. So in that the first pratyaya, that which is that sanadi pratyaya sanna. One second. Pratyaya pare karyam. Sanadi pratyaya. 1 second. I want to see san pratyaya. Okay. How to go to change? I'm just seeing where is sun, where I have written sun pratyaya, vip, nich, vip, sukha, sanadi pratyaya. Here I have written. Come. Okay. Anyway, no problem. So san pratyaya is that that karyam kartum icha, which is there in Sakshat Ashtadhyayi, like gat. In that pi pa ti shati, pipatishati, patitum ichchati. So anyway, that san ante kartari, so that is directly given to us, pipatishati. Out of this 12 pratyayas, only one form is given in wherever which we can add to dhatus. That is shown in the dhatu pata of Ashtadhyayi website. And nich is also shown, where it will come kim pathayati, patati patayati, gachati gamayati. Yang is also there in this. Sun is there. Nich, Young is also there. Young is what? Papathyate. What is the meaning of papathyate? Punah punaha patati iti. So Repetition. Repetition. Repeatedly, if somebody does something, then you can use yang pratyaya, which is added to dhatus. So papathyate. We'll see any other which dhatu which we know. And it will always be in Atmane, right? Atmanepadi rupam. Some common dhatus. Okay, first we'll filter out on the common dhatus, then we can see the rupam. Dhatu pataha. Add filters. I'll just add the Chittur Vichakshanaha, 46 common dhatus. And then we will see young kartari. So bhobhuyate. Then edate forms not. Vandate, vavandyate, punah punaha vandanam karoti, vavandyate. Momudyate, very very happy, repeatedly happy. Yayatyate, punah punaha prayatnam karoti. Nanandyate, punah punaha anandam anubhavati. Papatyate. Jejiyate, punah punaha jayam prapnoti. Modi varyaha nirvachane jejiyate. Punah punaha jayam prapnoti. Good example. Ramramyate, ramate. Deeptau, rarajyate. Bharatadeshaha bahvishu kridasu rarajyate. Cricket, hockey ityadishu kridasu. Sahate, sasahyate. Sasahyate. Hindavaha pancha varshani yavat sasahyante. Ayodhya sangharshe Hindavaha panchashata varshani yavat sasahyante. Sahate iti atra.
सासख्यं इन्दवः इत्युक्ते हा? इन्दवः हिन्दु हिन्दुः इति तस्य हिन्दु हिन्दवः बहुवचनं गुरुः गुरु गुरवः हिन्दवः नयन्ति नेनीयन्ते पेपीयन्ते ग्रीष्मकाले बालकाः जलं पेपीयन्ते बालकाः पेपीयन्ते तेष्ठीयन्ते But we don't use this much, right? Punah punah iti ukta kriyapadam upayujyate. Hereafter we can use. Paunah punyena. Then why to use all this? How to remember these forms first of all? Correct. Because we have this website, we can read these forms. Yadi jalaputam nasti chet, tari grantah avalokaniyah. Yatra sarvani rupani ekatra tari mahan kayah bhavati saha grantah. Mahakaya grantah bhavati. Punashcha asyapi karmani prayogah. Idanim balakaihi geetam soshruyate. सः वदति मास्तु तव संस्कृतं अहमन्यत्र गच्छामि इति बहु कन्फ्यूजन् भवति महोदय मास्तु यंग लुक इति अपरम् एवम् अत्र यंग इति तर्हि अस्माकं पाठ्यक्रमे केवलं तस्य परिचयः अस्ति सन्यंगो सन्नन्तस्य च धातोः अभ्यासस्य प्रथमस्य एकाचः द्वे स्तः अजादेः तु द्वितीयस्य इति इदानीम् अत्र किम् उक्तं वर्तते इत्युक्ते अत्र एकं पदं भवन्तः केवलं स्मरन्तु अभ्यासस्य अभ्यासः अभ्यासः इस् अ संज्ञापदम् इन् व्याकरणशास्त्रम् अभ्यासः नाम द्वित्वं डबल डुप्लिकेट द्वित्वं. So if you see all these forms that we just now saw, there is some duplication, no? Shasha, shushrushate, then gaga, jigishati, pipatishati, pipa, papa, jigamishati, didrukshate for pashyati. So so that dvitvam. So this sutra tells what is the prakriya. सन्नन्तस्य यङन्तस्य च धातोः अभ्यासस्य कस्य अभ्यासस्य प्रथमस्य एकाचः एकाच् अनेकाच् एकाच् मीन्स एकाच् देन अनेकाच् संज्ञा सूत्राणि we saw now in the first book of Vyakaranam eka ach, if there is only one ach varna in the dhatu it is ekach. Anekach, what is the name? कोऽपि स्मरति वा? प्रथमं पुस्तकम् अस्ति किल अस्माकं व्याकरणस्य तत्र यदि in the dhatu रूपम if there is more than one vowel it is called anekach. So based on whether it is ekach or anekach dhatuः then kasya varnasya duplication bhavati iti atra निर्देशः कृतः. तावदेव अस्य सूत्रस्य अभिप्रायः. अतः एव बुभुक्षा मध्ये ब ह्रस्वः भवति वा? द्वितीयस्य दीर्घः इति तत्र नियमाः सन्ति. तदेव अहं किञ्चित् अत्र कुत्रचित् अहं लिखितवान् तदेव न स्मरामि कुत्र इति. चितवान् जेयं तव्यं चेत प्रत्यये परे कार्यं नित्य सनादि प्रत्ययः अत्र सन्ति किन्तु अत्र क्यचित् यस्य अस्ति. अहं किमर्थं सन् प्रत्ययस्य तत्र का प्रक्रिया भवति इति मया न लिखितं पूर्वं. तत् द्रष्टुमेव अहं किञ्चित् अत्र अन्वेषणं कुर्वन् अस्मि. तत् न प्राप्नोमि अत्र. अनन्तरं प्राप्यते चेत् गणे स्थापयामि. पुनश्च अत्र सन्यतः सनि अतः अभ्यासस्य अतः इकारः भवति सन् प्रत्यये परे. अभ्यासस्य अपि इकारः भवति.
पठ् इति धातुः किल, पठ् इति धातुः, अभ्यासः नाम द्वित्वं, तर्हि प प ठ पपठ्, पुनश्च तत्र प्रथमस्य वर्णस्य इकारः भवति, तर्हि पीपट्, पुनश्च तत्र प्रक्रिया पीपठिषति इति, तदेव इकारः भवति इति, कस्य, अतः, अकारस्य, कस्य, अभ्यासस्य, कदा, सन् प्रत्यये परे, यदि सन् प्रत्ययः योजनीयः चेत् आदौ अभ्यासकार्यं भवति, तदनन्तरं सन् प्रत्ययः योज्यते चेत् तर्हि तत्र आदिमस्य अकारस्य इकारः भवति इति एकं लघु उदाहरणम् अत्र दत्तम् अस्ति। अत्र बहवः अन्तर्नियमाः भवन्ति, अपवादाः अन्तर्नियमाः भवन्ति, सर्वेषां ज्ञानं न आवश्यकम्, एतावत् परिचयः अस्ति चेत् पर्याप्तं। पठ् अभ्यासकार्येण पपठ्, पुनश्च अत्र अनेन सूत्रेण पिपठ्, पुनश्च सन् प्रत्ययः पिपठिषति। अग्रे गच्छामः। अयम् अस्माकम् अन्तिमः अस्ति। समासवृत्तिः अस्मिन् पाठे त्यक्ता, अतः अस्माकं पञ्चमी वृत्तिः अस्ति, एकशेषवृत्तिः। सकृत् उच्चरितः शब्दः सकृदेव अर्थं गमयति इति नियमः। यदि अहं वृक्षः इति वदामि तस्य अर्थः झटति स्फुरति, नो चेत् तस्य पदस्य प्रयोगः व्यर्थः। इदानीम् अहम् एकं पदं वदामि, क्रीडायां तत् पदम् अहं योजितवान्, किन्तु उत्तमम् अस्ति, परभृत्, परभृतः। अहम् अर्थमपि लिखामि, किन्तु भवन्तः मैच द फॉलोइंग कुर्वन्तु। काकः, कोकिलः। इदानीं परभृत् कः, परभृतः कः, कोकिलः कः, काकः कः? भृत् नाम बिभर्ति, पोषयति, बिभर्ति, बिभर्ति, पोषयति, भृत् इत्यस्य। परान् बिभर्ति, परान् पोषयति, कः? काकः। कोकिलः। काकः, काकः कोकिलं पोषयति। काकः कोकिलवत्सं पोषयति। So the word in Sanskritam is called parabhrut for kakah, and kokilah poshitah bhavati kakena, atah kokilasya krute parabhrutah. So parabhrut parabhrutah iti padadvayam. Astu kakah iti vadami चेत् झटिति अस्माकं मनसि काकपदार्थस्य चित्रणं भवति। सः एव सामान्यः नियमः, तदेव उच्यते अत्र प्रथमे वाक्ये। इति नियमः। कः नियमः? सकृत् उच्चारितः शब्दः, सकृत्, सकृत् नाम अट् वन्स्, अर्थं गमयति, प्रापयति इति नियमः। किन्तु अत्रापि कश्चन अपवादः अस्ति। शिष्यमाणः लुप्यमानार्थाभिधायी इति। लुप्यमान अर्थ अभिधायी इति। शिक्ष्यमाणः, शिष्यमाणः नाम शिक्ष्यमाणः, लुप्यमान अर्थ अभिधायी, तादृशः शब्दः उच्चारितः चेत् झटिति मनसि तस्य अर्थः न स्फुरति। उदाहरणं किं भवति अत्र इत्युक्ते, अयमेव एकशेषवृत्तेः मूलम्। सत्सु अपि अनेकेषु शब्देषु उच्चारणीयेषु एकः शिष्यते, सः लुप्यमान अर्थाभिधायी भवेत्। द्वन्द्वापवादः एकशेषः इति प्रसिद्धिः। इत्युक्ते इदानीं पेरेंट्स् इत्यस्य कृते संस्कृतभाषायां किं पदमस्ति? मातापितः, माता मातापितरौ, पितरौ, पितरौ एव। माता पितरौ इति प्रायः पदं भवेत्, किन्तु व्यवहारे केवलं पितरौ इति उच्यते। इदानीं पितरौ इति उच्यते चेत् अस्माकं मनसि विकल्पद्वयं, m प्लस् f वा 2f वा इति। इदानीम् अस्माकं संस्कृतौ तु स्पष्टं m प्लस् f एव,
इदानीम् अन्यत्र विदेशं गच्छामि, पितरौ इति वदामि चेत् एतदपि शक्यते किल? 2m खलु? 2f अपि भवितुमर्हति, 2m अपि भवितुमर्हति। हा विदेशेषु 2m अपि भवितुमर्हति, 2f अपि भवितुमर्हति, 2f + 2m अपि भवितुमर्हति। अतः कश्चन क्लेशः, अर्थः झटिति न स्फुरति अस्माकं मनसि, यतोहि अत्र एकस्य पदस्य लोपः क्रियते। सामान्यतः द्वन्द्वः एवं भवति, माता च पिता च माता पितरौ, किन्तु पितरौ इति द्वन्द्वस्य अपवादः, एकशेषः, एकः एव पदं शिष्यते, अवशिष्यते, ओन्ली वन रिमैन्स्। सो द्वन्द्वस्य अपवादः एकशेषः इति प्रसिद्धिः। किन्तु अत्रापि नियमाः सन्ति। किमर्थं पितरौ इति उक्तम् एकशेषत्वेन, न मातरौ इति? ಏಕಶೇಷತ್ವೇನ ಪಿತರೌ ಅಂತಾನೆ ಹೇಳಿದ್ದಾರೆ, ಮಾತರೌ ಅಂತ ಹೇಳಿಲ್ಲ, ಯಾಕೆ? ಪುರುಷ ಪ್ರಧಾನ. ಮೋಸ ಮೋಸ. ಇಲ್ಲ, ತತ್ರ ನಿಯಮಾः सन्ति, अत्र केचन सरलाः नियमाः सन्ति। इदानीम् एकशेषत्वेन द्वयोः पदयोः मध्ये कस्य पदस्य प्रयोगः कर्तव्यः इत्यत्र इदानीं तद्भवतु। एकविभक्तौ यानि स्वरूपाणि एव दृष्टानि तेषाम् एकः एव शिष्यते, अन्ये तु लुप्यन्ते। एतत्तु सरलमस्ति। इदानीम् एषः रामः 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 रामो ಅಂತ ಹೇಳಿದ್ರೆ ಎರಡು ಸಲ ರಾಮ ಅಂತ ಹೇಳ್ದಂಗಾಯ್ತು. ದಿಸ್ ಇಸ್ ವೆರಿ ಸಿಂಪಲ್ ರೂಲ್, ಇಸ್ ಜಸ್ಟ್ ವಚನಂ. ಮೂರಿದೆ, ಮೂರಕ್ಕಿಂತ ಜಾಸ್ತಿ ಅಂದ್ರೆ ವನಂ ಚ ವನಂ ಚ ವನಂ ಚ इति द्वन्द्व समासस्य अपेक्षा नास्ति। वनानि इति वदामः चेत् तर्हि अत्र अनेकानि पदानि, किन्तु अत्र एकः एव शिष्यते। देवी च देवी च देवी इत्यत्र देव्यः, एतत्तु वचनप्रयोगः। अत्र समानरूपाणां रामः रामः राम। इदानीं विरूपाणाम् उदाहरणम्, अत्र सरूपाणि समानानि रूपाणि यानि एकस्मिन्नेव विभक्तौ सन्ति। इदानीम् अहं लिखामि रामं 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 रामं, रामं च अವಾಗ ಏನು ಹೇಳಬೇಕು? ಏಕಶೇಷತ್ವೇನ ರಾಮಂ ಚ ಅಂದ್ರೆ ಏನು ಬರುತ್ತೆ ಇಲ್ಲಿ? ರಾಮೌ ಬರುತ್ತೆ। इदानीं ನಾನು ದೇವೀಂ ಚ इति लिखामि, ದೇವೀಂ ಚ ಅವಾಗ ಏನು ಹೇಳಬೇಕು? ದೇವಿ। ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ದ್ವಿವಚನ ಏನು ಬರುತ್ತೆ? ದೇವ್ಯೌ ದೇವ್ಯೌ ಅಂತ ಹೇಳಬೇಕು। ಸೊ ಸಮಾನ ರೂಪಂ ಸಮಾನ ವಿಭಕ್ತಿ, ಏಕವಿಭಕ್ತೌ ಸಮಾನ ವಿಭಕ್ತೌ ಸಮಾನಾನಿ ರೂಪಾಣಿ ದೃಷ್ಟಾನಿ, ವನಂ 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 ಸಮಾನಾನಿ ರೂಪಾಣಿ ಪುನಶ್ಚ ವಿಭಕ್ತಿ अपि ಸಮಾನ, ತದಾ ತೇಷಾಂ ಏಕಃ ಏವ ಶಿಷ್ಯತೆ, ಅನ್ಯೇ ತು ಲುಪ್ಯಂತೆ। ಸೊ ಈ ಮೂರು ಸಲ ಹೇಳೋದಾದ್ರೆ ಒಂದು, ಬಟ್ ಸೇಮ್ ವಿಭಕ್ತಿ ಇರಬೇಕು ಅಂತ ನಿಯಮ। ಇವಾಗ ವಿರೂಪಾಣಾಂ ಸಮಾನ ಅರ್ಥಾನಾಂ, ಪದ ಬೇರೆ, ವಕ್ರದಂಡ ಕುಟಿಲ ದಂಡ, ವಕ್ರದ ಅರ್ಥ ಬಟ್ ಅರ್ಥ ಸೇಮ್, ಬಟ್ ಇವಾಗ ಎರಡು ಸೇರ್ಕೊಂಡು ನಾನು ಒಂದೇ ಪದ ಹೇಳ್ಬೇಕಂದ್ರೆ ವಕ್ರದಂಡೌ, ವಕ್ರದಂಡ ಅಂದ್ರೆ ಕುಟಿಲ ದಂಡ, ಬಟ್ ಇನ್ಸ್ಟೆಡ್ ಆಫ್ ಟೆಲಿಂಗ್ ವಕ್ರದಂಡಶ್ಚ ಕುಟಿಲ ದಂಡಶ್ಚ ಐ ಕ್ಯಾನ್ ಸಿಂಪ್ಲಿ ಸೇ ಐದರ್ ವಕ್ರದಂಡೌ ಆರ್ ಕುಟಿಲ ದಂಡೌ, ಅರ್ಥಃ ಸಮಾನಃ ಕಿಂತು ಪದಂ ಭಿನ್ನಂ, ಅತ್ರಾಪಿ ಏಕಶೇಷ ವೃತ್ತಿಃ। ಇಬ್ರು ಇರ್ಬೋದಲ್ಲಿ, ವಕ್ರದಂಡ ಅಂದ್ರೆ ಗಣಪತಿ ಮಾತ್ರ ಅಂತಲ್ಲ, ಗಜನೂ ಆಗುತ್ತಲ್ವಾ, ಒಂದ್ ದೊಡ್ಡ ಗಜ ಒಂದ್ ಚಿಕ್ಕ ಗಜ, ವಕ್ರದಂಡ ಕುಟಿಲ ದಂಡ ಅಂತ ಎರಡು ಹೆಸರು ಇಟ್ಕೊಂಡಿದ್ದಾರೆ ಯಾರು, ಇಬ್ಬರನ್ನು ಕರಿಯಪ್ಪ ಅಂತ ಏನು ಗಜಪಾಲಕಃ ವದತಿ, ತರ್ಹಿ ವಕ್ರದಂಡಂ ಚ ಕುಟಿಲದಂಡಂ ಚ ಆಹ್ವಯ ಇತಿ ನ ವದತಿ, ವಕ್ರದಂಡೌ ಆಹ್ವಯ ಇತಿ ವದತಿ, ಕುಟಿಲದಂಡೌ ಆಹ್ವಯ ಇತಿ ವದತಿ, ಏಕಶೇಷ। ಇವಾಗ ಮುಂದೆ ಚರ್ಚೆ ಮಾಡಿದ್ವಿ, ಏನು ಮಾತಾ ಚ ಪಿತಾ ಚ ಯಾದ್ ಇರ್ಬೇಕು? ಪುಮಾನ್ ಸ್ತ್ರೀಯಾ ಇತಿ ಸೂತ್ರಂ, ಸ್ತ್ರೀಯಾ ಸಹ
स्त्रिया सह उक्तः पुमान् शिष्यते। स्त्रिया सह उक्तौ, क्षम्यताम्, उक्तौ, उक्तिः नाम प्रयोगः। स्त्रिया सह उक्तौ पुमान् शिष्यते, तल्लक्षणः एव विशेषः चेत्। हंसश्च हंसी च, अत्र हंसौ इति। मयूरश्च मयूरी च मयूरौ। ಇದು ಒಂದ್ಸಲಿ ನಾವು ಅಷ್ಟಾಧ್ಯಾಯಲ್ಲಿ ನೋಡೋಣ. ಸೊ ಇಲ್ಲಿ ಇದಿದೆ, ಪುಮಾನ್ ಸ್ತ್ರೀಯ, ಸ್ತ್ರೀಯಾ ಸಹ, ಸ್ತ್ರೀಯ ನಾಮ ತೃತೀಯ ವಿಭಕ್ತಿ, ಮಹಿಳೆಯಾ ಸಹ ಉಕ್ತೌ, ಉಕ್ತಿ ಸೂಕ್ತಿ ಉಕ್ತೌ ಪುಮಾನ್ ಶಿಷ್ಯತೆ, ಮಾತಾಪಿತರೌ ಪಿತರೌ. ಇದು ಸ್ಪಷ್ಟ ಅಲ್ವಾ? ಈ ಭಾಗ ಒಂದ್ಸಲಿ ನನ್ಗೆ ಅರ್ಥ ಆಗ್ತಿಲ್ಲ, ನಾನು ಅಷ್ಟಾಧ್ಯಾಯ ಓಪನ್ ಮಾಡ್ತೀನಿ. ಪುಮಾನ್ ಸ್ತ್ರೀಯ ಅಲ್ಲಿ ಏನ್ ಕೊಟ್ಟಿದ್ದಾರೆ ನೋಡಿ. ಸೂತ್ರಪಾಠ. ಮಹೋದಯ, ಇಲ್ಲಿ ಇಲ್ಲಿ ಪುಲ್ಲಿಂಗ ಸ್ತ್ರೀಲಿಂಗ ಎರಡೂ ಇದೆ. ಹಂಸಶ್ಚ ಹಂಸೀಚ, ಆದ್ರಿಂದ ಗಂಡು ಹೆಣ್ಣು ಎರಡನ್ನು ಸೇರಿಸಿದ್ದು ಹಂಸೌ ಅಂತ ಅಂತಾರೆ ಅಂತ. ಮಯೂರ ಮಯೂರಿ, ಮಯೂರ ಅನ್ನೋದು ಪುರುಷ, ಇದು ಮಯೂರ್ ಅನ್ನೋದು ಸ್ತ್ರೀ, ಎರಡನ್ನು ಸೇರಿಸಿದ್ರೆ ಮಯೂರೌ ಅಂತ. ಮಹೋದಯ, ಹಂಗೇನೆ ಕ್ಲಾಸ್ ಅಲ್ಲಿ ಎಷ್ಟು ಜನ ಹೆಂಗಸ್ರಿದ್ರು ಒಬ್ರು ಗಂಡಸ್ರು ಕೂತ್ಕೊಂಡ್ರು ಅಂದ್ರೆ ಭವಂತಹ ಅಂತಾನೆ ಹೇಳ್ಬೇಕು, ಭವತಃ ಅಂತಾನೆ ಹೇಳ್ಬೇಕು. ಆತರ ಪುರುಷ ಪ್ರಧಾನ. ಕರೆಕ್ಟ್. ಏನ್ ಮಾಡಕ್ಕಾಗಲ್ಲ. ಹೊಸ ಇಲ್ಲಿ ಏನ್ ಹೇಳಿದಾರಂದ್ರೆ, ಇವಾಗ ಈ ದಿ ಸೆಕೆಂಡ್ ಹಾಫ್ ಆಫ್ ದಿ ಸೆಂಟೆನ್ಸ್, ತಲ್ಲಕ್ಷಣ ಏವ ವಿಶೇಷ ಚೇತ್ ಅಂದ್ರೆ, ಹಂಸದಲ್ಲಿ ಯಾನಿ ಲಕ್ಷಣಾನಿ ಸಂತಿ ಸಮಾನ ಧರ್ಮ ಭವೇತ್. ತತ್ರ ಹಂಸಿ ಇತ್ಯಸ್ಮಿನ್ ಪದಾರ್ಥೆ ಅಪಿ ತೇವ ಸಮಾನಾಹ ಧರ್ಮಾಹ ಭವೇಯುಃ, ತದಾ ಏವ ಹಂಸೌ. ಇದಕ್ಕೆ ಅಪವಾದ ಅಂದ್ರೆ, ಇವಾಗ ಯು ಕ್ಯಾನಾಟ್ ಸೇ ಕುಕ್ಕುಟಶ್ಚ ಮಯೂರೀಚ, ಕುಕ್ಕುಟಶ್ಚ ಮಯೂರೀಚ, ಇಲ್ಲಿ ನಾವು ಏಕಶೇಷ ಮಾಡಕ್ಕಾಗಲ್ಲ. ಯಾಕಂದ್ರೆ ಸಮಾನಾನಿ ಲಕ್ಷಣಾನಿ ನ ಸಂತಿ, ಸಿಮಿಲರ್ ಕ್ಯಾರೆಕ್ಟರಿಸ್ಟಿಕ್ಸ್ ಆರ್ ನಾಟ್ ದೇರ್ ಇನ್ ಕುಕ್ಕುಟ ಅಂಡ್ ಮಯೂರಿ. ಸೊ ಯು ಕಾನ್ ಸೇ ಕುಕ್ಕುಟ ಮಯೂರ್ಯೌ. ಸೂಕರ, ಸೂಕರದಲ್ಲಿ ಇದೆಯಾ ಸೂಕರ? ಏನಂದ್ರೆ ಇವಾಗ ಮಿಸ್ಟರ್ ಅಂಡ್ ಮಿಸಸ್ ಇದ್ರೆ ಮಿಸ್ಟರ್ ನ ದ್ವಿವಚನ ಹೇಳ್ಬೋದು. ಮಿಸ್ಟರ್ ಒಬ್ರು ಮಿಸಸ್ ಇನ್ನೊಬ್ರದ್ದು ಆಗ್ದಾಗ ಆವಾಗ ಜೋಡಿ ಮಾಡಕ್ ಆಗಲ್ಲ ಅಂತ ಹೇಳ್ತಿದ್ದಾರೆ. ಮಿಕ್ಸ್ ಆಗಲ್ಲ, ಅದು ಹೈಬ್ರಿಡ್ ಆಗ್ಬಿಡುತ್ತೆ, ಕ್ರಾಸ್ ಬ್ರೀಡ್ ಆಗ್ಬಿಡುತ್ತೆ. ಇಲ್ಲೂ ಏನೋ ಒಂದು ಪುಂಯೋಗ ದಾಖ್ಯಾಯಾಮ್ ಅಂತ ಪ್ರಾಯ ಇನ್ನೊಂದು ಸೂತ್ರ ಇದೆ ಇಲ್ಲಿ, ಅಪವಾದ ಏನೋ ಇರ್ಬೋದು. ಯಾಕಂದ್ರೆ ಇಂದ್ರಶ್ಚ ಇಂದ್ರಾಣೀಚ ಇಂದ್ರೇಂದ್ರಾಣ್ಯೌ ಅಂತ ಇದೆ. ಏನಕ್ಕೆ ಅಂತ ಗೊತ್ತಿಲ್ಲ, ಅದು ಇನ್ನೊಂದು ಸೂತ್ರ ಇರ್ಬೋದು, ಇರ್ಲಿ. ಸೊ ಇದು ಒಂದು ಭಾಗ ಆಯ್ತು. ಈಗ ಭ್ರಾತೃಪುತ್ರೌ ಸ್ವಸೃದುಹಿತೃಭ್ಯಾಂ, ಭ್ರಾತೃಶಬ್ದಃ ಸ್ವಸೃಶಬ್ದೇನ, ಪುತ್ರಶಬ್ದಃ ದುಹಿತೃಶಬ್ದೇನ. ಅಣ್ಣ ತಂಗಿ, ಮಗ ಮಗಳು, ಅದನ್ನು ಜೋಡಿ ಆಗತ್ತಲ್ವಾ. ಭ್ರಾತಾಚ ಸ್ವಸಾಚ, ಸ್ವಸ ನಾಮ ಸಿಸ್ಟರ್, ಆವಾಗ ಭ್ರಾತರೌ. ಪುತ್ರಶ್ಚ ಪುತ್ರೀಚ ದುಹಿತಾಚ ಪುತ್ರೌ. ಸಹ ಉಕ್ತೌ ಚ ಶಿಷ್ಯೇತೆ. ಇಲ್ಲೂ ಕೂಡ ಬ್ರದರ್ ಅಂಡ್ ಸಿಸ್ಟರ್ ಅಲ್ಲಿ ಭ್ರಾತರೌ, ಸನ್ ಅಂಡ್ ಡಾಟರ್ ಅಲ್ಲಿ ಪುತ್ರೌ ಇತಿ ವ್ಯವಹಾರ. ಇದಾನಿಂ ಅತ್ರ ಅಸ್ತಿ ಮಾತೃಶಬ್ದೇನ ಸಹ ಉಕ್ತೌ ಪಿತೃಶಬ್ದಃ ವಾ ಶಿಷ್ಯತೆ. ಇದಕ್ಕೆ ಒಂದು ಸೂತ್ರ ಕೊಟ್ಬಿಟ್ಟಿದ್ದಾರೆ, ಮಾತಾಚ ಪಿತಾಚ ಪಿತರೌ. ಬಟ್ ಇಲ್ಲಿ ವಿಕಲ್ಪ ಅಂತ ಹೇಳಿದ್ದಾರೆ ವಾ, ಅದಕ್ಕೋಸ್ಕರ ಉದಾಹರಣೆ ಎರಡು ಕೊಟ್ಟಿದ್ದಾರೆ. ವಿಕಲ್ಪೇನ ಪಿತರವ್ ಅಂತ ಹೇಳ್ಬೋದು, ಮಾತಾ ಪಿತರವ್ ಅಂತಾನು ಹೇಳ್ಬೋದು. ವಿಕಲ್ಪ ಇಲ್ಲಿ ಅಲ್ಲೂ ವಿಕಲ್ಪ ಹೇಳಿಲ್ಲ. ಸೊ ವಿ ಕೆನಾಟ್ ಸೇ ಸ್ವಸೃ ಮಾತಾ ಮಾತರೌ, ಸ್ವಸೃ ಸ್ವಸರೌ. ವಾಟ್ ಇಸ್ ದಿಸ್ ಥಿಂಗ್? ಸ್ವಸಾ ಸ್ವಸಾರೌ ಸ್ವಸಾರಃ. So we can't say here
Vikalpena we can't say Bhrat Swasarau, Putra Duhitarau, not allowed. But in here Vikalpaha is permitted. Pitarau or Mata Pitarau. In Nataka and all, we use Mata Pitarau eva. ಸ್ವಲ್ಪ ಹೆಣ್ಮಕ್ಳಿಗೆ ಸಮಾಧಾನ ಆಗುತ್ತೆ ಇದರಿಂದ. ಹೆಣ್ಮಕ್ಳಿಗೆ ಸ್ವಲ್ಪ ಸಮಾಧಾನ ಆಗುತ್ತೆ. ದೇ ವಿಲ್ ಬಿ ಲಿಟಲ್. ಇವಾಗ ಗಂಡಸರನ್ನ ಈ ಪ್ರಶ್ನೆ ಕೇಳಿದ್ರೆ ನಾವೇನ್ ಉತ್ತರ ಕೊಡ್ತೀವಿ ಗೊತ್ತಾ? ಇದು ಪಾರ್ಶಾಲಿಟಿ ಅಂತ ನೀವ್ ಹೇಳ್ಬೋದು ಪಿತರವ್ ಅನ್ನೋದು. ಬಟ್ ನಮ್ದು ಉತ್ತರ ಏನ್ ಗೊತ್ತಾ? ನಿಮ್ ಹೆಸರು ಹಾಕಿದ್ರು ಹಾಕದೇ ಇದ್ರು ಪ್ರಥಮ ಸ್ಥಾನ ಯಾವಾಗ್ಲೂ ನೀವೇ ನಮ್ ಜೀವನದಲ್ಲಿ. ಅದು ನಮ್ಮ ಉತ್ತರ. ಹೌದು ಹೌದು, ಪಕ್ಷಪಾತ ಸ್ವಲ್ಪನೂ ಇಲ್ಲ. ನಮ್ ಭಾವ ಶುದ್ಧವಾದಂತ ಭಾವ ನಮ್ದು. ಮದರ್ ಇಸ್ ಮದರ್. ಅಸ್ತು ಅಗ್ರೆ ಗಚ್ಚಾಮಃ. ಇದಾನಿಂ ನಪುಂಸಕಂ ಅನಪುಂಸಕೇನ ಏಕೇವತ್ ಚ ಅಸ್ಯ ಅನ್ಯತರಸ್ಯಾಂ. ಅನಪುಂಸಕೇನ ಸಹ ಉಕ್ತೌ ನಪುಂಸಕಂ ಶಿಷ್ಯತೇವ. ಈಗ ಶುಕ್ಲಃ ಪಟಃ ಶುಕ್ಲಾ ಶಾಟಿ ಶುಕ್ಲಂ ವಸ್ತ್ರಂ. ಈಗ ನನ್ನ ಹತ್ರ 3 ಪದಾರ್ಥ ಇದೆ. ಒಂದು ಪುಲ್ಲಿಂಗ ಪದಾರ್ಥ ಇದೆ, ಪಟಃ ಅಂದ್ರೆ ಮ್ಯಾಟ್, ಶಾಟಿ ಶಾಟಿಕ ಇದು ಸ್ತ್ರೀಲಿಂಗ ಆಯ್ತು, ವಸ್ತ್ರಂ ನಪುಂಸಕಲಿಂಗ ಆಯ್ತು, ಕ್ಲಾತ್. ಇವಾಗ ಈ 3 ನನ್ನ ಹತ್ರ 3 ಬಿಳಿದು ಇದೆ ಅಂತ ಹೇಳ್ಬೇಕು. ಐ ಹ್ಯಾವ್ 3 white. I have to tell I have 3 white items. So should I use for all 3? Should I say I have ime trayah shuklah, or should I say imah tisrah shuklah, or should I say imani trini shuklani? So in such situations we will go by default for napumsakam. Imani trini shuklani. Imani trini shuklani. ಹಾ, ಇದ್ರಲ್ಲಿ ಸ್ತ್ರೀಲಿಂಗಕ್ಕೂ ಇಲ್ಲ ಪುಲ್ಲಿಂಗಕ್ಕೂ ಇಲ್ಲ, ನಪುಂಸಕಲಿಂಗಕ್ಕೆ. ಕ್ರಿಶ್ಚಿಯನ್ಕೂ ಇದು. ಇವಾಗ ನಪುಂಸಕನ್ಗೆ ಕರೆಕ್ಟ್. ಈಗ ಅಭ್ಯಾಸ ನೋಡ್ಬೇಡ ಬೇಗ. ವ್ಯಾಕರಣಶಾಸ್ತ್ರೆ ಕತಿ ವೃತ್ತಯಃ ಸಂತಿ? ಪಂಚವೃತ್ತಯಃ. ವಿಗ್ರಹಃ ನಾಮಕಃ ವೃತ್ತಿ ಬೋಧಕಂ ವಾಕ್ಯಂ. ವೃತ್ತಿ ಬೋಧಕಂ ವಾಕ್ಯಂ. ಇವಾಗ ಇದು ವೃತ್ತಿ, ಇಮಾನಿ ಶುಕ್ಲಾನಿ. ಇದಕ್ಕೆ ವಿಗ್ರಹ ಇದೆ, ಶುಕ್ಲಃ ಪಟಃ ಶುಕ್ಲ ಶಾಟಿ ಶುಕ್ಲಂ ವಸ್ತ್ರಂ ತಾನಿ. ಅಥವಾ ಪಿತರೌ, ಇದಕ್ಕೆ ವಿಗ್ರಹ ವಾಕ್ಯಂ ಮಾತಾ ಚ ಪಿತಾ ಚ. ಪುತ್ರೌ, ಇದಕ್ಕೆ ವಿಗ್ರಹ ವಾಕ್ಯಂ ಪುತ್ರಶ್ಚ ದುಹಿತಾ ಚ. ಸೊ ವೃತ್ತಿ ಬೋಧಕಂ ವಾಕ್ಯಂ ವಿಗ್ರಹ ಭವತಿ. ಸಿಂಪಲ್. ನೆಕ್ಸ್ಟ್ ಕೃತ್ ಪ್ರತ್ಯಯಃ ಕಸ್ಮಾತ್ ಭವಂತಿ? ಕೃದಂತಾತ್. ಧಾತೌ ಧಾತೌ. ಡ್ಯಾಶ್ ಪ್ಲಸ್ ಡ್ಯಾಶ್ ಕೃದಂತ. ಕೃದಂತ धातु प्लस कृत. कस्मात् इति एकवचनमस्ति, अतः धातोः कृत् प्रत्ययः भवन्ति. ಯಾದ್ ಆದ್ಮೇಲೆ ಯಾದಕ್ಕೆ ಸೇರಿಸಬೇಕು ಅಂತ ಕೇಳ್ತಿರೋದು ಇಲ್ಲಿ. ಧಾತು ಕೃತ್ ಸೇರಿಸಿದ್ರೆ ಕೃದಂತ ಶಬ್ದ ಬರುತ್ತೆ ಅಂತ. ತದ್ಧಿತ ಪ್ರತ್ಯಯ ಕಸ್ಮಾತ್ ಭವಂತಿ? ಪ್ರಾತಿಪದಿಕಾತ್. ಸುಬಂತಾತ್. ಇಲ್ಲಿ ಏನ್ ಕೊಟ್ಟಿದ್ದಾರೆ ಒಂದ್ಸಲಿ ನೋಡ್ಬೇಡ. ಪ್ರಾತಿಪದಿಕನ ಸುಬಂತನ ಅಂತ. ತದ್ಧಿತ ವೃತ್ತಿ ಸಾಕ್ಷಾತ್ ಕೊಟ್ಟಿಲ್ಲ, ಸುಬಂತ ಅಂತ ಕೊಟ್ಟಿದ್ದಾರೆ ಮಹೋದಯ. ತದ್ದಿತ ವೃತ್ತಿಲಿ ಸುಬಂತ ಆರೋ ತದ್ದಿತ ಪ್ರತ್ಯಯ ಅಂತ ಕೊಟ್ಟಿದ್ದಾರೆ ನೋಡಿ ಇಲ್ಲಿ. ಸುಬಂತ. So we should take this as subanta. Okay. So take the answer as subantat bhavati iti. Subantat. Because they say no in shashti vibhakti meaning in tena raktam ragat. So here the answer will be subantat. Then kasya samasasya apavadah ekasheshah? ದ್ವಂದ್ವ ಸಮಾಸಸ್ಯ. ದ್ವಂದ್ವಸ್ಯ. ದ್ವಂದ್ವ. ಕೃದಂತಂ ಪದಂ ಚಿತ್ವಾ ಪ್ರತ್ಯಯಸ್ಯ ನಾಮಲಿಖತ. ಇಲ್ಲಿ ಕೃದಂತ ಪದ ಯಾವುದು? ಜಗತಃ ಕರ್ತ ಕೃಷ್ಣಃ.
ಆಗುತ್ತೆ ಇಲ್ಲಿ ಕೃ ಧಾತು ತೃಚ್ ಕೃ ಪ್ಲಸ್ ತೃಚ್. ತೃಚ್ ಆಲ್ವೇಸ್ ರಿಮೆಂಬರ್, ಈ ತಾ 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 ಬಂದ್ರೆ ಅದಕ್ಕೆ ತೃಚ್ ಪ್ರತ್ಯಯ ಆಗುತ್ತೆ ಅಂತ. ಸರ್ವದಾ ಮನಃ ಜೇಯಂ ಭವೇತ್. ಇದು ಯತ್ ಜೇಯಂ ಜೇಯಂ ಯಾವ್ದು ಕೃತ್ ಪ್ರತ್ಯಯ ಅಂದ್ರೆ ಯತ್ ಕೃತ್ ಪ್ರತ್ಯಯ. ರಮಣೀಯ ಪಂಥಾಃ ಅಸ್ತು. ಕುದಂತಪದಂ ರಮಣೀಯಃ. ಪ್ರತ್ಯಯ ಅಸ್ತ ಅಂತ ಇದೆಯಲ್ಲ ಅದ ರಮಣೀಯ ಪಂಥಾಃ. ಇದು ರಮಣೀಯ ಪಂಥಾಃ ಅಸ್ತು. ಇದು ಬಹುವಚನ ತರ ಇದೆ, ಬಟ್ ಇದು ಏಕವಚನ ಶಬ್ದ. ಪಂಥಾಃ ಪಂಥಾಃ ಪಂಥಾನೌ ಪತಃ. ಪಥಿನ್ ಶಬ್ದ, ಇದು ಪಾತ್ ಅಂತ ಹೆಸರು. ಸೊ ಇದು ರಮಣೀಯ ಯಾವ ಪ್ರತ್ಯಯ ಅಂತ ಹೇಳ್ಬೇಕು? ಈ ಪ್ರತ್ಯಯ ಅಣೀಯರ್. ರಮಣೀಯ. ಅಣಿಯರಲ್ಲಿ ಯಾವಾಗ್ಲೂ ಈಯ ಅಂತ ಬರುತ್ತೆ, ನೀಯ ನೀಯ ಅಂತ ಬರುತ್ತೆ. ಇಲ್ಲಿ ರಕಾರ ಇರೋದ್ರಿಂದ ಆಗಿದೆ. ಸ್ನಾತಂ ಅತ್ರ ತೈಹಿ ನದ್ಯಾಂ ಸ್ನಾತಂ. ಅತ್ರ ಸ್ನಾತಂ ಸ್ನಾತಂ ಪ್ರತ್ಯಯ ಸ್ನಾತಂ ಭೂತಾರ್ಥೆ, ಭೂತಕಾಲಾರ್ಥೆ. ಪಠಿತಂ ಗತಂ ಸ್ನಾತಂ ತಪ್ರತ್ಯಯ. ಯಾವುದು ಮಹೋದಯ? ಸ್ನಾತಂ ತ ಪ್ರತ್ಯಯ. ಛಾತ್ರಾಃ ಪಾಠಾನ್ ಪಠಿತವಂತಃ. ಇಲ್ಲಿ ಪದ ಯಾವುದು? ತವತು ಪ್ರತ್ಯಯ. ಪಠಿತವಂತಃ ತವತು. ವನಿತಾಃ ಪೂಜನೀಯಾಃ. ಅನಿಯರ್. ಇಲ್ಲೂ ಕೂಡ ಅನಿಯರ್. ಇದು ಸ್ಪಷ್ಟವಾಯಿತು. ವಿಗ್ರಹವಾಕ್ಯಂ ವಿಲಿಖ್ಯ ಪ್ರತ್ಯಯಂ ನಿರ್ದಿಶತ. ದಾಶರಥಿಃ. ದಶರಥಸ್ಯ ಅಪತ್ಯಂ ಪುಮಾನ್. ಪ್ರತ್ಯಯಃ ಗಾಂಗೇಯಃ. ಗಂಗಾಯಾಃ ಅಪತ್ಯಂ ಪುತ್ರಃ ಅಪತ್ಯಂ ಪುಮಾನ್. ಪ್ರತ್ಯಯ ಢಕ್. ಸ್ತ್ರೀಭ್ಯೋ ಢಕ್. ಕಾಷಾಯಂ. ಕಷಾಯೇನ ರಕ್ತಂ. ಕಷಾಯೇನ ರಕ್ತಂ. ಪ್ರತ್ಯಯಃ ಅದು ಬುಕ್ ಅಲ್ಲಿ ಸರಿಯಾಗಿ ಕಾಣಿಸ್ಲಿಲ್ಲ, ಸೊ ಸಪರೇಟ್ ಅಂತ ಇದೆ. ಅಣ್ಣ. ಶ್ರೀಮಾನ್. ವಿಗ್ರಹವಾಕ್ಯ ಶ್ರೀಮಾನ್. ಅಸ್ಯ ಅಸ್ಮಿನ್ ವಾ ಅಂತ ಏನೋ ಬಂತಲ್ಲ. ಅಸ್ತಿ. ಶ್ರೀಹಿ ಅಸ್ಯ ಅಸ್ಮಿನ್ ಅಸ್ತಿ ವಾ. ತರ್ಹಿ ಅತ್ರ ಪ್ರತ್ಯಯಃ ಮತ್ತು ಪಶುತಾ. ಪಶೋರ್ಭಾವಃ. ಪಶೋಃ ಭಾವಃ. ಪ್ರತ್ಯಯಃ ಪಶೋರ್ಭಾವಃ ನಿತ್ಯಃ. ತಲ್ ಪ್ರತ್ಯಯಃ ವಾ? ತಲ್ ಪ್ರತ್ಯಯಃ. ಉತ್ತಮ. ನಿಪುಣತ್ವಂ. ನಿಪುಣಸ್ಯ ಭಾವಃ. ಪ್ರತ್ಯಯಃ ತ್ವಂ ದಾರ್ಢ್ಯಂ. ದಾರ್ಢ್ಯಂ. ದೃಢಸ್ಯ ಭಾವಃ. ಶ್ಯೈ. ಶುಕ್ಲಿಮಾ. ಶುಕ್ಲಿಮಾ. ಶುಕ್ಲस्य ಭಾವः एव. ಪ್ರತ್ಯಯಃ प्रत्ययः इमानिच् प्रति इमानिच् ಮನಿಚ್ಚ ಇಮನಚ್ಚ इमनच् ಅನಿಚ್. इमनिच्
ನಿ ಮ ನಿ ಇಮನಿಚ್ ಇಮನಿಚ್ ಅನಿಶ್ಚ. ಇಮನಿಚ್ ಇಮನಿಚ್ ಪ್ರತ್ಯಯ. ಪಿಪಠಿಷತಿ ಪಿಪಠಿಷ ವಿಗ್ರಹವಾಕ್ಯಂ ಪಠಿತುಂ ಪಠಿತುಂ ಇಚ್ಛಾ. ಪಠಿತುಂ ಇಚ್ಛತಿ. ಇಚ್ಛತಿ ಹಾ. ಸನ್ ಪ್ರತ್ಯಯ. ಸನ್ ಪ್ರತ್ಯಯ. ಪಠ ಪ್ಲಸ್ ಸನ್. ದಾಕ್ಷಿಹಿ ದ್ರಾಕ್ಷಿ ದಕ್ಷಸ್ಯ ಅಪಾನ್ ಪತ್ಯಂ ಪುಮಾನ್ ಪತ್ಯಂ ದಕ್ಷಸ್ಯ ಸ್ತ್ರೀ ಅಪಾನ್. ಸ್ತ್ರೀ ಪತ್ಯಂ ಹಾ. ಪುಮನ್ ಪುಮನ್ ಇವ. ಈ ಪ್ರತಿ ಇಯ ಪ್ರತ್ಯಯ ಗೈ ಇಯ. ಈ ಈಯ. इदानीम् अत्र किम् एकशेषवृत्तिः. रामौ वेरी ईसि. ರಾಮೌ ರಾಮಶ್ಚ ಪ್ಲಸ್ ರಾಮಶ್ಚ. वनानि ವನಂ ಚ ವನಂ ಚ ವನಂ ಚ ವನಂ ವನಂ ಚ ಚ ವನಂ ಚ. कुटिलदण्डौ ಕುಟಿಲದಂಡೌ ವಕ್ರದಂಡೌ ಕುಟಿಲ कुटिलदण्ड वक्रदण्डः. ವಕ್ರದಂಡಃ ಚ. मयूरौ ಮಯೂರಃ ಮಯೂರಿ. भ्रातरौ ಭ್ರಾತಾ ಭ್ರಾತಾ ಸ್ವಸಾಚ पितरौ ಮಾತಾ ಚ ಪಿತಾ ಚ. ಮಾತಾ ಪಿತಾ ಚ. ಮಾತಾ ಚ ಪಿತಾ ಅದೇ ಚ. ಈ ಒಂದು ಭಾಗನೇ ಬೇಡ ಅಂತ ಹೇಳೋದು. ಹೌದು ಮಹೋದಯ. ಆ, ಇದು ಬೇಡ. ಬಟ್ ಏನಂದ್ರೆ ಅಡ್ವಾಂಟೇಜ್ ಎಕ್ಸರ್ಸೈಸ್ ಅಲ್ಲಿ ಇರೋದೇ ಕೇಳ್ತಾರೋ. ಸೊ ಎಲ್ಲಾ ಸೂತ್ರನು ಪೂರ್ತಿ ಕಲಿಬೇಕು ಅಂತಿಲ್ಲ. ಈ 6 ಕಲ್ತ್ಕೊಂಡ್ರೆ ಬರ್ದ್ಬಿಡ್ಬೋದು. ಇದು ತವತು ತವತು ತವತು. ಸ್ತ್ರೀಭ್ಯೋ ಡಕ್ಕೆ ಒಂದ್ 2 ನೆನ್ಪಿಟ್ಕೊಂಡಿರಿ. ಗರುಡಾಗೆ ಯಾರು ಆಂಜನೇಯಗೆ ಆಂಜನೇಯ ಅಂಜನಾಯಾಹ ಅಂಜನಾಯಾಹ. ಮತ್ತೆ ಭೀಷ್ಮಂದು ಗಾಂಗೇಯ. ಈ 3 ನೆನ್ಪಿಟ್ಕೊಂಡ್ಬಿಟ್ರೆ ಸ್ತ್ರೀಭ್ಯೋ ಡಕ್ ಆಗ್ಬಿಡುತ್ತೆ. ಎಕ್ಸಾಂಪಲ್ ಬರ್ದ್ಬಿಡ್ಬೋದು ಮಹೋದಯ. ಅದು ಇದು ವೃತ್ತಿ ಬರೆಯೋದೇ ಇರೋದು. ವೃತ್ತಿ ನೀವು ಅದೇ ಭಾಷೆಯಲ್ಲಿ ಬರಿಬೇಕು ಅಂತೇನಿಲ್ಲ. ಸ್ವಂತ ಭಾಷೆಯಲ್ಲಿ ಬರೀಬಹುದು. ಸ್ತ್ರೀ ಪ್ರತ್ಯಯ ಅಂತೇಭ್ಯ ಶಬ್ದೇಭ್ಯ ಧಕ್ ಪ್ರತ್ಯಯಸ್ಯ ಧಕ್ ಪ್ರತ್ಯಯ ಪ್ರಯೋಗಃ ಕ್ರಿಯತೆ. ಅಷ್ಟೇ. ಆ ವೃತ್ತಿ ಏನಾದ್ರೂ ಇಟ್ಕೊಳ್ಳಿ. ಭೂತಕಾಲಾರ್ತೆ ಭೂತಕಾಲಾರ್ತೆ ನಿಷ್ಠ ನಾಮಕ್ ತವತು ಇತ್ಯನಯೋಃ ಪ್ರತ್ಯಯೋಃ ಪ್ರಯೋಗಃ ಕ್ರಿಯತೆ. ಏನಾದ್ರೂ ಭಾವಾರ್ತೆ ಇಲ್ಲ ಕರ್ತ್ರಾರ್ತೆ ಮುಲ್ ಪ್ರತ್ಯಯಃ ತೃಚ್ ಪ್ರತ್ಯಯಃ ಚ ಇತ್ಯನಯೋಃ ಪ್ರತ್ಯಯೋಃ ಬರ್ದ್ಬಿಟ್ರೆ ಆಗೋಯ್ತು. पुमान् स्त्रिया स्त्री शब्देन सह यदि पुं शब्दः प्रयुक्तः तर्हि एकशेषः तत्र पुरुष शब्दस्य पुं शब्दस्य एव भवति. ಭವತಿ ಸ್ಯಾತ್ ಅಂತ ಸೇರಿಸ್ಬಿಡ್ಬೇಕು. ಮಹೋದಯಂಗ್ ಈ ಟ್ಯಾಕ್ಟಿಕ್ಸ್ ಎಲ್ಲ ಚೆನ್ನಾಗ್ ಬರುತ್ತೆ. ಅದಕ್ಕೆ ಪದ್ಯ ಭಾಗದಲ್ಲಿ 50 ಬಂದಿದ್ದು. ಈ ಸ್ಯಾತ್ ಅಂದ್ರೆ ಏನೋ ಒಂಥರ ಒಂದ್ ಲೆವೆಲ್ ವ್ಯಾಕರಣ ಲೆವೆಲ್ ಅಂತ ತೋರ್ಸೋದು ಅಷ್ಟೇ ಅದು. ಪಂಡಿತರ ಭಾಷೆ. ನಮ್ದು ವೃತ್ತಿ ಪಾಠ ಆಯ್ತು. ಎಕ್ಸಾಮ್ಗೆ ಆಯ್ತು. ಸೊ ಈಗ ಮತ್ತೆ ಏನ್ ಕ್ಲಾಸ್ ಬೇಡ. ನಾಳಿದ್ದೆಲ್ಲ ಎಕ್ಸಾಮ್ ಆದ್ಮೇಲೆ ಸಮಾಸ ಪ್ರಕರಣ ಮಾಡೋಣ. ಎಷ್ಟಾದ್ಮೇಲೆ ಎಲ್ಲ ಕಾಫಿ ಕುಡಿಯಕ್ ಹೋಗೋಣ. ಡೆಫಿನೆಟ್ಲಿ ಸೋಮವಾರ. ಅತಿ ಅವಶ್ಯಕ ಕಾಫಿ. ಅಲ್ಲ ಟೆಸ್ಟ್ ಬೇಗ ಮುಗಿಸ್ ಹೋಗ್ಬಿಡ್ತಾರೆ. ಅವರೆಲ್ಲ ಇರಿ ಅಂತ ಹೇಳ್ಬೇಕು. ಎಲ್ಲ ಮುಗಿಸ್ಬಿಟ್ಟು ಎಲ್ಲ ಕಾಫಿ ನೀವೇ ಹೋಗೋದು ಬೇಗ ಓಡೋಗಿ. ನಾವುಗಳೆಲ್ಲ ಬರಿತಾ ಕೂತಿರ್ತೀವಿ. ಪ್ರತಿ ಸಲನು ಅಲ್ಲಿ ಹೋಗಿ ಕೃಷ್ಣ ವೈಭವಲ್ಲಿ ಕಾಫಿ ಕುಡಿಯಲ್ವಾ?